इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। भारत अमेरिका देशयोर्मध्ये अन्तरिम व्यापारसन्धेः संरचना द्वयोः देशयोर्मध्ये वर्धमानं गहनं विश्वासं गतिशीलतां च प्रतिबिम्बयतीति प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तम्। प्रधानमन्त्री नरेन्द्रमोदी द्विदिवसीय आधिकारिक यात्रायां मलेशिया देशे अस्ति। द्विपाक्षिक सम्मेलने सहभागिन सह सन्धिपत्राणि च हस्ताक्षरिष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः दक्षिण छत्तीसगढ़स्य जगदलपुरे बस्तरपण्डुम 2026 इति भव्य जनजातीय सांस्कृतिक उत्सवस्य उद्घाटनम् अकरोत्। इस्लामाबादनगरे मस्जिद विस्फोटस्य भारतेन निन्दा कृता। उक्तञ्च पाकिस्तानदेशः अन्येषु दोषारोपयन् स्वयं भ्रान्तौ स्थातुमिच्छति। अपि च BCCI इत्यनेन अंडर-19 इति पुरुषाणां क्रिकेट विश्वकप इति विजेत्रे भारतीयदलाय 7.5 कोटिरूप्यकाणां पुरस्कारस्य घोषणा कृता। अथ वार्ताः विस्तरेण। भारत अमेरिका देशौ अद्य अघोषयतां यत् तौ परस्परलाभप्रद व्यापारस्य विषये अन्तरिम सन्धेः प्रारूपं प्राप्तवन्ताविति। वाणिज्योद्योग मन्त्रालयः भारत अमेरिका संयुक्त वक्तव्यं समुल्लेखयन् उक्तवान् यत् एतत् प्रारूपं विस्तृतस्य भारतामेरिकयोः द्विपाक्षिक व्यापाराय प्रतिबद्धतां पुनः दृढीकरोतीति। संयुक्त वक्तव्यानुसारम् अमेरिका देशः भारतीय वस्तूनाम् उपरि 18% पारस्परिक शुल्कं प्रवर्तयिष्यति। भारतं सर्वेषु अमेरिकीय औद्योगिक वस्तूनाम् अमेरिकीय खाद्य कृषि उत्पादानां च विस्तृत श्रेण्याः शुल्कं निष्कासयिष्यति उतो वा न्यूनीकर्तुं शक्नोति च। प्रधानमन्त्री नरेन्द्र मोदी इमं सन्धिप्रारूपं महत्वपूर्णं वर्तते इति अमन्यत्। देशयोश्च मध्ये सुदृढसम्बन्धेषु व्यक्तिगत प्रतिबद्धतायै अमेरिकादेशस्य राष्ट्रपतये डोनाल्ड ट्रम्पाय सः धन्यवादान् वितरयन् सामाजिक प्रसारमाध्यमे अकथयत् यत् एषा संरचना भारत अमेरिका सहभागित्वस्य वर्धमानं गहनं विश्वासं गतिशीलतां च प्रतिबिम्बयतीति। श्रीमोदी अवदत् यत् एतत् भारतस्य परिश्रमिभ्यः, कृषकेभ्यः, उद्यमिभ्यः, नवोद्योगिभ्यः, मत्स्यजीविभ्यश्च नूतनान् अवसरान् उद्घाटयित्वा मेक इन इंडिया इत्येतं सुदृढं करोतीति। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य अवदत् यत् अन्तरिम समन्वयस्य संरचना परस्परं लाभप्रदं भारत अमेरिका व्यापार सहभागित्वं साधयिष्यतीति। सामाजिक प्रसारमाध्यमे डॉक्टर जयशंकरः अवदत् यत् एषा संरचना भारतीय निर्यातकेभ्यः इतोप्यधिक विपणिप्रवेशम् अवसराञ्च सुनिश्चितं करिष्यतीति। सः अवदत् यत् नूतनानि दृश्यानि उद्घाटितानि सन्ति यानि मेक इन इंडिया इत्यस्य प्रोत्साहनं करिष्यन्ति। कृषिकल्याणमन्त्री शिवराज सिंह चौहानः भारत अमेरिका अन्तरिम व्यापार सन्धेः प्रशंसाम् अकरोत् येन भारतीय कृषकाणां पूर्ण संरक्षणं भवतीति च उक्तवान् सः। हमारे सारे उत्पाद जो हमारा किसान पैदा करते हैं वो पूरी तरह से सुरक्षित है। उल्टे निर्यात के लिए हमको बाजार मिलेगा। हमारा बासमती चावल अमेरिका में धूम मचाएगा। 18% उस पर टैरिफ घट के हो गया है। हमारे मसाले जाएंगे, हमारे टेक्सटाइल अगर जाएगा तो कपास के किसानों को फायदा होगा। अमेरिकादेशस्य राजदूतः सर्जियो गोर इत्यनेन उक्तं यत् व्यापार आर्थिक सहयोग विषये भारत अमेरिका देशयोः संयुक्त वक्तव्यं राष्ट्रपतिना डोनाल्ड ट्रम्पेन प्रधानमन्त्रिणा नरेन्द्र मोदिना च प्रशंसितम्। सामाजिक प्रसारमाध्यमे एक्स इत्यत्र एकस्मिन् सन्देशे सः संयुक्त वक्तव्यं साधयितुं द्वयोः नेत्रोः नेतृत्वं दूरदृष्टिश्च स्वीकृतवान् तथा च द्विपाक्षिक सम्बन्धेषु नूतनं चरणम् इति अवोचत्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सौम्येव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। विदेश मन्त्रालयस्य प्रवक्ता
रणधीर जायसवालः अद्य अवदत् यत् भारतस्य मलेशिया देशेन सह व्यापकः रणनीतिकः सम्बन्धः अस्ति, यस्य मूलानि ऐतिहासिकैः सांस्कृतिकैश्च सम्बन्धैः सह निहितानि सन्ति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः मलेशिया देशस्य यात्रायाः विषये जायसवालः अवदत् यत् यात्रावधौ विविधाः समृद्धाः कार्यक्रमाः आयोज्यन्ते। सः अवदत् यत् एषा यात्रा उभयोः देशयोः मध्ये पारस्परिकान् सम्बन्धान् अपि सुदृढीकरिष्यति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य छत्तीसगढ़राज्यस्य बस्तरमण्डले आयोजिते बस्तर पण्डुं महोत्सवे समारोहम् उद्घाटयन्ती अवदत् यत् बस्तरप्रदेशस्य जनाः जीवनम् उत्सवरूपेण यापयन्ति। सा उक्तवती यत् बस्तरपण्डुं महोत्सवेन देशः विश्वश्च बस्तरप्रदेशस्य समृद्धाम् आदिवासी संस्कृतिम् अवलोकयितुं शक्नोति। बस्तर की सुंदरता को देखकर लगता है कि माँ दंतेश्वरी ने स्वयं इसे अपने हाथों से सजाया है। यहाँ का कलाकार, यहाँ का कला, यहाँ का आर्टिस्टिक, यहाँ के कल्चर को देखने को मिला। इसीलिए ये छत्तीसगढ़ भारतवर्ष में ऐसे राज्य है जहाँ भव्यता से परिपूर्ण, संस्कृति से परिपूर्ण। राष्ट्रपतिः उक्तवती यत् बस्तरप्रदेशः गत 40 वर्षेभ्यः माओवादिनाम् आतङ्किसमस्यया पीडितः आसीत्, येन आदिवासीसमुदायः, युवजनाः, दलितवर्गाश्च अत्यधिकतया प्रभाविताः अभवन्। सा अवदत् यत् माओवादी हिंसां विरुध्य केन्द्रसर्वकारेण कृतेन निर्णायककार्याचरणेन अस्मिन् क्षेत्रे दीर्घकालात् विद्यमानं भयम्, असुरक्षा, अविश्वासश्च शनैः शनैः समाप्तं जायते। 4 दशकों तक ये क्षेत्र माओवादी से ग्रस्त रहा था। इस कारण यहाँ के निवासियों ने अनेक कष्ट झेले। सबसे ज्यादा नुकसान यहाँ के युवाओं, आदिवासियों और दलित भाई बहनों को हुआ है। भारत सरकार की माओवादी आतंक निर्णायक कार्रवाई और परिणाम स्वरूप वर्षों से व्याप्त असुरक्षा, भय और अविश्वास का वातावरण अब समाप्त हो रहा है। अस्मिन् उद्घाटन समारोहे छत्तीसगढ़स्य राज्यपालः रमण डेका, मुख्यमंत्री विष्णुदेव साई, केन्द्रीय राज्यमन्त्री तोखन साहू च उपस्थिताः आसन्। इस्लामिक स्टेट्स इति नाम्ना कुख्यातः समूहः पाकिस्तानस्य राजधान्याम् इस्लामाबाद नगरे एकस्मिन् मस्जिद मध्ये कृतस्य आत्मघाती विस्फोटस्य दायित्वं स्व्यकरोत्, यस्मिन् ह्यः शुक्रवासरे नमाजकाले न्यूनातिन्यूनं 36 जनाः मृताः, 77 जनाश्च व्रणिताः अभवन्। इस्लामिक स्टेट्स इत्ययं स्वस्य टेलीग्राम वाहिन्यां प्रसारिते एकस्मिन् वक्तव्ये अस्य आक्रमणस्य दायित्वं स्व्यकरोत्। भयोत्पादकसमूहः एकं चित्रमपि प्रकाशितवान्, यस्मिन् आक्रमणकाली सैफुल्ला अंसारी भुशुण्डिं धारयन् मुखमाच्छाद्य तर्जयन् दृश्यते। अयं समूहः विचारधारायाः विरोधीति वर्ण्यते। भारतदेशेन च अस्यां दुर्घटनायां शोकः प्रकटितः। उक्तञ्च पाकिस्तानदेशः अन्येषु दोषारोपयन् स्वयं भ्रान्तौ स्थातुमिच्छति। वाणिज्योद्योगमन्त्री पीयूष गोयलः अद्य अवदत् यत् भारतीय निर्यातृभ्यः भारत अमेरिका अन्तरिम व्यापार सन्धेः अन्तर्गतं 50% पारस्परिक शुल्कम् अधुना 18% यावत् न्यूनीकृतम् अस्ति इति। अद्य अपराह्ने नवदेहलीनगरे भारत अमेरिका संयुक्त वक्तव्यस्य विषये प्रसारमाध्यमान् सम्बोधयन् श्री गोयलवर्यः अवदत् यत् चीन, पाकिस्तान, बांग्लादेश, वियतनाम इत्यादीनां प्रतिवेशिनां देशानाम् अपेक्षया भारतस्य शुल्कं न्यूनम् अस्ति इति। श्री गोयलवर्यः अधोरेखितवान् यत् अयं व्यवहारः देशस्य कृषिक्षेत्रस्य, दुग्धक्षेत्रस्य च रक्षणं करोति इति। किसानों का, डेयरी का, उसको मद्देनजर रखते ये जो यूनाइटेड स्टेट्स और भारत के बीच जॉइंट स्टेटमेंट फाइनलाइज हुआ, विश्व के समक्ष रखा गया, इसका देश के कोने कोने में स्वागत हुआ है। भारतीय क्रिकेट नियंत्रण परिषदा भारतीय पुरुषवर्गस्य अंडर 19 क्रिकेट विश्वचषक स्पर्धा विजेतृदलाय तेषां सहयोगिभ्यश्च चयनसमितये च 7.5 कोटिरूप्यकाणां पुरस्कारस्य घोषणा कृता इति वार्ताः।